श्री सीताराम स्तोत्रम् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपते वसिष्ठानुमताचार्यं सतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिदिवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्दनार्धभुजां मध्यं कुङ्कुमार्धकुचस्थलिं चपालं कृतहस्ताब्जं पद्मालङ्क्रियपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वररसप्रभां दिव्यसिंहासनासीनं दिव्यस्त्रवस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्यन्योक्षणकाक्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पतिम् इमौ युवां प्रणम्याहं भुजाम्यद्य कृतार्थताम् अनेन स्तोत्रीयः स्तुत्यं रामसीता च भक्तितः तस्य तौ तनुतां पुण्या सम्पदः सकलार्थदा एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमतां पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामान् वाप्नुयात् इति हनुमत्कृतं श्री सीताराम स्तोत्रं सम्पूर्णम्।